मातङ्गीस्तव आराध्यमातः चरणाम्बुजे ते ब्रह्मादयो विश्रुतकीर्तिमापुः अन्ये परं वा विभवं मुनीन्द्राः परां श्रियं भक्तिभरेण चान्ये नमामि देवीं नवचन्द्रमौलिं मातङ्गिनीं चन्द्रकलावतंसाम् आम्नाय कृत्य प्रतिबद्धिदातं प्रबोधयन्तीं हृदि सादरेण चिरेण लक्ष्यं प्रददातु राज्यं स्मरामि भक्त्या जगतामधीशे वलित्रयाङ्गं तव मध्यमम्ब नीलोत्पलं श्रुश्रियमावहन्तीं कान्त्या कटाक्षै जगतां त्रयाणां विमोहयन्तीं सकलान् सुरेशि कदम्बमालाञ्छितकेशपाशां मातङ्गकन्यां हृदि भावयामि ध्यायेत् आरक्तकपोलबिम्बं बिम्बाधरन्यस्तललामवश्यम् आलोललीलाकमलायताक्षं मन्दस्मितं ते वदनं महेशि स्तुत्यानया शङ्करधर्मपत्नीं मातङ्गिनीं वाग्दिदेवतां तां स्तुवन्ति ये भक्तियुता मनुष्याः परां श्रियं नित्यमुपाश्रयन्ति इति मातङ्गीस्तव सम्पूर्ण।